सर्वेभ्यो नमो नमः। अहमद्यैव संस्कृतसंवर्धनप्रतिष्ठानपक्षतः मुद्रापितं पुस्तकद्वयम्, एकं गोलपरिभाषा अनन्तरं लीलावती इति पुस्तकद्वयं प्राप्तवान्। सिद्धान्तज्योतिषछात्रैः एवं गणितज्ञैः च अवश्यं स्वीकर्तव्यमिदं पुस्तकद्वयं। गोलपरिभाषायां तत्र श्लोकः, पदच्छेदः, अनन्तरं इंग्लिश् कामेण्ट्री अपि प्रदत्तं वर्तते। स्वयं बालकाः अपि पठितुं शक्नुवन्ति, तथा एतैः प्रकाशितम्। एवमेव बहवः ग्रन्थाः लीलावतीविषये सन्ति, तथापि महता परिश्रमेण एतैः इदं पुस्तकं प्रकाशितं वर्तते इति भाति। किमर्थमित्युक्तौ तत्र सहस्राधिकपुटानि सन्ति। एवमेव एकैकस्यापि श्लोकस्य पदच्छेदः, शब्दार्थः, भावार्थः, अन्वयः, तात्पर्यम्, एवमेव तत्र कोष्ठकानि, तत्र छात्राणां बुद्धेः विकासार्थं प्रश्नादिकमपि प्रदत्तं। महान् परिश्रमः दृश्यते अत्र, तथा एतैः प्रकाशितं। तदर्थं बेसिक् पुस्तकं भवति सिद्धान्तज्योतिषस्य, एवमेव गणितशास्त्रस्य च भास्कराचार्य विरचितलीलावती पुस्तकं महता परिश्रमेण एतैः प्रकाशितं। तदर्थं तेभ्यः सर्वेभ्यः अपि धन्यवादाः।